श्री गणेशाय नमः। श्री विष्णवे नमः। अथ एकादशी स्तोत्रम्। ॐ एकादश्याहमहं तिथि पुण्या सर्वार्थसाधिनीं विष्णोः प्रियतमा तस्या कीर्तयेयं गुणोत्तमां सर्वपापहरं पुण्यं मोक्षदां धर्मवर्धिनीम् एकादशीं नमस्यामि भुक्तिमुक्तिफलप्रदां व्रतेन तपसा सार्धं या कृता विष्णुपूजनं स हि याति हरिं धाम सर्वसिद्धिफलप्रदं कृताया न कृता वापि स्मृतायापि हि मानवैः सर्वदोषविनाशाय सा तिथिशुभदा सदा अन्नदानं सहस्राणि तीर्थयात्रा शतान्यपि न लभन्ते फलं येन तत्फलं लभते तिथिः गृहस्थो वा वने वासन् यो भजेत मधुसूदनम् एकादश्यां विशेषेण स याति परमां गतिम् न वेदपाठनं तावत् न दानं न च यागकृत् यथा फलं प्रदात्येषा एकादश्यां कृता क्रिया दारिद्र्यं रोगमायांसि दोषदुःखादिकं तथा एकादशी विनाशाय स्वयमेव समर्था सदा श्रद्धया यो हरेः भक्त संकीर्तनपरायण सदा कुर्यात् व्रतं पुण्यं तिथि एकादशीं शुभां फलश्रुतिं पठे नित्यं स्तोत्रमेतत्सदा यतः सर्वसौख्यं लभे नित्यं विष्णुलोकं स गच्छति सर्वसौख्यलभे नित्यं विष्णुलोकं स गच्छति। ॐ श्री विष्णवे नमः। इति श्री एकादशी स्तोत्रम् श्री हरिचरणार्पणमस्तु। श्री सूर्याय नमः। अथ श्री आदित्यहृदयस्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ये स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो यस्करो रविः
अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋग्जजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तमेष सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामस यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेष्टहृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ॐ श्री सूर्यनारायणाय नमः श्री लक्ष्मीनारायणाभ्यां नमः अथ लक्ष्मी नृसिंहस्तोत्रम् ध्यानम् ॐ लक्ष्मीशोभितवामभागममलं सिंहासने सुन्दरं सव्ये चक्रधरं च निर्भयकरं वामेन चापं वरं सर्पाधीशकृतान्तपत्रममलं श्रीवत्सवक्षस्थलं वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीनृसिंहं विभुम् ॐ श्री लक्ष्मीनृसिंहाय नमः अथ स्तोत्रम् नमोऽस्तु लीलामयविग्रहाय स्वरूपदृष्ट्या हतसद्भ्रमाय नमः परानन्दपरालयाय स्वभावसम्पत्तिमहोदयाय नमो गुणानां पतये महिम्ने विकारधाम्नेऽखिलकारणाय नमो जगद्भासयते गरिम्णे
सते चिदात्मा कृतये गुणाय त्वामादिरस्यासि निदानमध्यं विश्वाकृतिस्त्वं प्रलयो विभुस्त्वं त्वं सर्वयोनिस्त्वं सर्वयोनिस्त्वं सर्वसोऽसि त्वं सर्वसश्च नमः पुरस्तादथ पार्श्वयोस्ते पश्चान्नमो ते बहिरीश्वरस्य पूर्णाद्वितीयाय नमः पराय अणीयसेनन्तचिदे परस्मै वह्ने स्फुलिङ्गायव वारिभक्ष्य सिन्धोरिवोघा इव वासनानां भवन्ति तिष्ठन्ति वियन्ति यत्र ब्रह्माण्डसङ्गास्तमजं प्रपद्ये यदीक्षया जनिरस्या प्रमेया विभुर्नृसिंहो वरदो ममास्तु येनाहमस्मिन् विविधे न सर्गे सम्प्रेरितः कालविनष्टदृष्टिः यस्यादेशात् सर्गकर्मप्रवृत्तो भूत्वाप्यहं कालसम्मूढचेताः स पुण्यवाचा मम श्रेष्ठमेताम् अलङ्करोतु प्रभविष्णुरीशः इहैष लोके यसमीक्ष्य बद्धो मायागुणैः कामयते तु कामान् यच्छन्नमुष्मय्यैहा प्रमेयो हरन्तनन्तो निमिषं प्रसीद नमो नियन्त्रे नियमालयाय नमो जगन्मोहतमोरुणाय नमो नृसिंहाय विलासधाम्ने नमः शिवायामितविक्रमाय नमो मनोदूरचराय वाचामनिर्देश्य पदाय भ्रूम्णे नमः स्वाभाषाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य नमः स्वभावसाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य इति श्री लक्ष्मी नृसिंहस्तोत्रम् श्री विष्णवे नमः। अथ एकादशी स्तोत्रम्। ॐ एकादश्याहमहं तिथि पुण्या सर्वार्थसाधिनीं विष्णोः प्रियतमा तस्या कीर्तयेयं गुणोत्तमां सर्वपापहरं पुण्यं मोक्षदां धर्मवर्धिनीम् एकादशीं नमस्यामि भुक्तिमुक्तिफलप्रदां व्रतेन तपसा सार्धं या कृता विष्णुपूजनं स हि याति हरिं धाम सर्वसिद्धिफलप्रदं कृताया न कृता वापि स्मृतायापि हि मानवैः सर्वदोषविनाशाय सा तिथिशुभदा सदा अन्नदानं सहस्राणि तीर्थयात्रा शतान्यपि न लभन्ते फलं येन तत्फलं लभते तिथिः गृहस्थो वा वने वासन् यो भजेत मधुसूदनम् एकादश्यां विशेषेण स याति परमां गतिम् न वेदपाठनं तावत् न दानं न च यागकृत् यथा फलं प्रदात्येषा एकादश्यां कृता क्रिया दारिद्र्यं रोगमायांसि दोषदुःखादिकं तथा एकादशी विनाशाय स्वयमेव समर्था सदा श्रद्धया यो हरेः भक्त संकीर्तनपरायण सदा कुर्यात् व्रतं पुण्यं तिथि एकादशीं शुभां फलश्रुतिं पठे नित्यं स्तोत्रमेतत्सदा यतः सर्वसौख्यं लभे नित्यं विष्णुलोकं स गच्छति सर्वसौख्यलभे नित्यं विष्णुलोकं स गच्छति। ॐ श्री विष्णवे नमः। इति श्री एकादशी स्तोत्रम्
श्रीहरिचरणार्पणमस्तु। श्रीसूर्याय नमः। अथ श्री आदित्यहृदयस्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयस्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ये स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो यस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्जजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्तेष वैभूतं तमेष सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। देवाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव। पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि
एवमुक्त्वा ततोऽगस्त्यो जगामस यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वेदं परमहर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेष्टहृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्य वधे भवत्। अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ॐ श्री सूर्यनारायणाय नमः। श्री लक्ष्मीनारायणाभ्यां नमः। अथ लक्ष्मी नृसिंहस्तोत्रम्। ध्यानम्। ॐ लक्ष्मीशोभितवामभागममलं सिंहासने सुन्दरं सव्ये चक्रधरं च निर्भयकरं वामेन चापं वरं सर्पाधीशकृतान्तपत्रममलं श्रीवत्सवक्षस्थलं वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीनृसिंहं विभुम्। ॐ श्री लक्ष्मीनृसिंहाय नमः। अथ स्तोत्रम्। नमोऽस्तु लीलामय विग्रहाय स्वरूपदृष्ट्या हतसद्भ्रमाय। नमः परानन्दपरालयाय स्वभावसम्पत्तिमहोदयाय। नमो गुणानां पतये महिम्ने विकारधाम्नेऽखिलकारणाय। नमो जगद्भासयते गरिम्णे सते चिदात्माकृतये गुणाय। त्वामादिरस्यासि निदानमध्यं विश्वाकृतिस्त्वं प्रलयो विभुस्त्वं। त्वं सर्वयोनिस्त्वं सर्वयोनिस्त्वं सर्वसोऽसि त्वं सर्वसश्च। नमः पुरस्तादथ पार्श्वयोस्ते पश्चान्नमो ते बहिरीश्वरस्य। पूर्णाद्वितीयाय नमः पराय अणीयसेऽनन्तचिदे परस्मै। वह्ने स्फुलिङ्गायव वारिभक्ष्य सिन्धोरिवोघा इव वासनानां। भवन्ति तिष्ठन्ति वियन्ति यत्र ब्रह्माण्डसङ्गास्तमजं प्रपद्ये। यदीक्षया जनिरस्या प्रमेया विभुर्नृसिंहो वरदो ममास्तु। येनाहमस्मिन् विविधे न सर्गे सम्प्रेरितः कालविनष्टदृष्टिः। यस्यादेशात् सर्गकर्म प्रवृत्तो भूत्वाप्यहं कालसम्मूढचेताः। सपुण्यवाचा मम श्रेष्ठमेताम् अलङ्करोतु प्रभविष्णुरीशः। इहैष लोके यसमीक्ष्य बद्धो मायागुणैः कामयते तु कामान्। यच्छन्नमुष्मय्यैहा प्रमेयो हरन्तनन्तो निमिषं प्रसीद। नमो नियन्त्रे नियमालयाय नमो जगन्मोहतमोरुणाय। नमो नृसिंहाय विलासधाम्ने नमः शिवायामितविक्रमाय। नमो मनोदूरचराय वाचामनिर्देश्य पदाय भ्रूम्णे। नमः स्वाभाषाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य। नमः स्वभाषाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य। इति श्री लक्ष्मी नृसिंहस्तोत्रम्। श्री विष्णवे नमः। अथ एकादशी स्तोत्रम्। ॐ एकादश्याहमहं तिथि पुण्या सर्वार्थसाधिनीं
विष्णोः प्रियतमा तस्या कीर्तयेयं गुणोत्तमां सर्वपापहरं पुण्यं मोक्षदां धर्मवर्धिनीं एकादशीं नमस्यामि भुक्तिमुक्तिफलप्रदां व्रतेन तपसा सार्धं या कृता विष्णुपूजनं स हि याति हरिं धाम सर्वसिद्धिफलप्रदं कृताया न कृता वापि स्मृतायापि हि मानवैः सर्वदोषविनाशाय सा तिथिशुभदा सदा अन्नदानं सहस्राणि तीर्थयात्रा शतान्यपि न लभन्ते फलं येन तत्फलं लभते तिथिः गृहस्थो वा वने वासन् यो भजेत मधुसूदनम् एकादश्यां विशेषेण स याति परमां गतिम् न वेदपाठनं तावत् न दानं न च यागकृत् यथा फलं प्रदात्येषा एकादश्यां कृता क्रिया दारिद्र्यं रोगमायांसि दोषदुःखादिकं तथा एकादशी विनाशाय स्वयमेव समर्था सदा श्रद्धया यो हरेः भक्त संकीर्तनपरायण सदा कुर्यात् व्रतं पुण्यं तिथि एकादशीं शुभां फलश्रुतिं पठे नित्यं स्तोत्रमेतत्सदा यतः सर्वसौख्यं लभे नित्यं विष्णुलोकं स गच्छति सर्वसौख्यलभे नित्यं विष्णुलोकं स गच्छति। ॐ श्री विष्णवे नमः। इति श्री एकादशी स्तोत्रं श्री हरिचरणार्पणमस्तु। श्री सूर्याय नमः। अथ श्री आदित्यहृदयस्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ये स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो यस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋग्जजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः
कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तमेष सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् देवाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामस यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेष्टहृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ॐ श्री सूर्यनारायणाय नमः श्री लक्ष्मीनारायणाभ्यां नमः अथ लक्ष्मी नृसिंहस्तोत्रम् ध्यानम् ॐ लक्ष्मीशोभितवामभागममलं सिंहासने सुन्दरं सव्ये चक्रधरं च निर्भयकरं वामेन चापं वरं सर्पाधीशकृतान्तपत्रममलं श्रीवत्सवक्षस्थलं वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीनृसिंहं विभुम् ॐ श्री लक्ष्मीनृसिंहाय नमः अथ स्तोत्रम् नमोऽस्तु लीलामय विग्रहाय स्वरूपदृष्ट्या हतसद्भ्रमाय नमः परानन्दपरालयाय स्वभावसम्पत्तिमहोदयाय नमो गुणानां पतये महिम्ने विकारधाम्नेऽखिलकारणाय नमो जगद्भासयते गरिम्णे सते चिदात्माकृतये गुणाय त्वामादिरस्यासि निदानमध्यं विश्वाकृतिस्त्वं प्रलयो विभुस्त्वं त्वं सर्वयोनिस्त्वं सर्वयोनिस्त्वं सर्वसोऽसि त्वं सर्वसश्च
नमः पुरस्तादथ पार्श्वयोस्ते पश्चान्नमो ते बहिरीश्वरस्य पूर्णाद्वितीयाय नमः पराय अणीयसेनन्तचिदे परस्मै वह्ने स्फुलिङ्गायव वारिभक्ष्य सिन्धोरिवोघा इव वासनानां भवन्ति तिष्ठन्ति वियन्ति यत्र ब्रह्माण्डसङ्गास्तमजं प्रपद्ये यदीक्षया जनिरस्या प्रमेया विभुर्नृसिंहो वरदो ममास्तु येनाहमस्मिन् विविधे न सर्गे सम्प्रेरितः कालविनष्टदृष्टिः यस्यादेशात् सर्गकर्मप्रवृत्तो भूत्वाप्यहं कालसम्मूढचेताः स पुण्यवाचा मम श्रेष्ठमेताम् अलङ्करोतु प्रभविष्णुरीशः इहैष लोके यसमीक्ष्य बद्धो मायागुणैः कामयते तु कामान् यच्छन्नमुष्मय्यैहा प्रमेयो हरन्तनन्तो निमिषं प्रसीद नमो नियन्त्रे नियमालयाय नमो जगन्मोहतमोरुणाय नमो नृसिंहाय विलासधाम्ने नमः शिवायामितविक्रमाय नमो मनोदूरचराय वाचामनिर्देश्य पदाय भ्रूम्णे नमः स्वाभाषाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य नमः स्वभावसाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य इति श्री लक्ष्मी नृसिंहस्तोत्रम् श्री विष्णवे नमः। अथ एकादशी स्तोत्रम्। ॐ एकादश्याहमहं तिथि पुण्या सर्वार्थसाधिनीं विष्णोः प्रियतमा तस्या कीर्तयेयं गुणोत्तमां सर्वपापहरं पुण्यं मोक्षदां धर्मवर्धिनीं एकादशीं नमस्यामि भुक्तिमुक्तिफलप्रदां व्रतेन तपसा सार्धं या कृता विष्णुपूजनं स हि याति हरिं धाम सर्वसिद्धिफलप्रदं कृताया न कृता वापि स्मृतायापि हि मानवैः सर्वदोषविनाशाय सा तिथिशुभदा सदा अन्नदानं सहस्राणि तीर्थयात्रा शतान्यपि न लभन्ते फलं येन तत्फलं लभते तिथिः गृहस्थो वा वने वासन् यो भजेत मधुसूदनम् एकादश्यां विशेषेण स याति परमां गतिम् न वेदपाठनं तावत् न दानं न च यागकृत् यथा फलं प्रदात्येषा एकादश्यां कृता क्रिया दारिद्र्यं रोगमायांसि दोषदुःखादिकं तथा एकादशी विनाशाय स्वयमेव समर्था सदा श्रद्धया यो हरेः भक्त संकीर्तनपरायण सदा कुर्यात् व्रतं पुण्यं तिथि एकादशीं शुभां फलश्रुतिं पठे नित्यं स्तोत्रमेतत् सदा यतः सर्वसौख्यं लभे नित्यं विष्णुलोकं स गच्छति सर्वसौख्यलभे नित्यं विष्णुलोकं स गच्छति। ॐ श्री विष्णवे नमः। इति श्री एकादशी स्तोत्रम् श्री हरिचरणार्पणमस्तु। श्री सूर्याय नमः। अथ श्री आदित्यहृदयस्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं
दैवतैश्च समागम्य दृष्टुमभ्यागतोरणम् उपगम्याब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ये स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो यस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋग्जजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तमेष सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् देवाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामस यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा
धनुरादाय वीर्यवान् रावणं प्रेष्टहृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्य वधे भवत्। अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ॐ श्री सूर्यनारायणाय नमः। श्री लक्ष्मीनारायणाभ्यां नमः। अथ लक्ष्मी नृसिंहस्तोत्रम्। ध्यानम्। ॐ लक्ष्मीशोभितवामभागममलं सिंहासने सुन्दरं सव्ये चक्रधरं च निर्भयकरं वामेन चापं वरं सर्पाधीशकृतान्तपत्रममलं श्रीवत्सवक्षस्थलं वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीनृसिंहं विभुम्। ॐ श्री लक्ष्मीनृसिंहाय नमः। अथ स्तोत्रम्। नमोऽस्तु लीलामय विग्रहाय स्वरूपदृष्ट्या हतसद्भ्रमाय नमः परानन्दपरालयाय स्वभावसम्पत्तिमहोदयाय नमो गुणानां पतये महिम्ने विकारधाम्ने खिलकारणाय नमो जगद्भासयते गरिम्णे सते चिदात्मा कृतये गुणाय त्वामादिरस्यासि निदानमध्यं विश्वाकृतिस्त्वं प्रलयो विभुस्त्वं त्वं सर्वयोनिस्त्वं सर्वयोनिस्त्वं सर्वसोऽसि त्वं सर्वसश्च नमः पुरस्तादथ पार्श्वयोस्ते पश्चान्नमो ते बहिरीश्वरस्य पूर्णाद्वितीयाय नमः पराय अणीयसेनन्तचिदे परस्मै वह्ने स्फुलिङ्गायव वारिभक्ष्य सिन्धोरिवोघायव वासनानां भवन्ति तिष्ठन्ति वियन्ति यत्र ब्रह्माण्डसङ्गास्तमजं प्रपद्ये यदीक्षया जनिरस्या प्रमेया विभुर्नृसिंहो वरदो ममास्तु येनाहमस्मिन् विविधे न सर्गे सम्प्रेरितः कालविनष्टदृष्टिः यस्यादेशात् सर्गकर्मप्रवृत्तो भूत्वाप्यहं कालसम्मूढचेताः सपुण्यवाचा मम श्रेष्ठमेताम् अलङ्करोतु प्रभविष्णुरीशः इहैष लोके यसमीक्ष्य बद्धो मायागुणैः कामयते तु कामान् यच्छन्नमुष्मय्यैहा प्रमेयो हरन्तनन्तो निमिषं प्रसीद नमो नियन्त्रे नियमालयाय नमो जगन्मोहतमोरुणाय नमो नृसिंहाय विलासधाम्ने नमः शिवायामितविक्रमाय नमो मनोदूरचराय वाचामनिर्देश्य पदाय भ्रूम्णे नमः स्वाभाषाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य नमः स्वभावसाखिलभाषकाय प्रमाणमात्रे जगदीश्वरस्य। इति श्री लक्ष्मी नृसिंहस्तोत्रम्।